व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य तृतीयपादस्य व्याख्यानं चलति। अद्य ईषदसमाप्तौ कल्पदेश्यदेशीयरः इति सूत्रविषये व्याख्यानं भवति। पूर्वं काशिका दृष्ट्या एतस्य कीदृशः विचारः तद्विचार्यते, अनन्तरं महाभाष्य दृष्ट्या विचारः भवति। अत्र काशिकाकारः वदति यत् सम्पूर्णता पदार्थानां समाप्तिः। किं तात्पर्यम् इत्यस्य? तत्र एवं प्रवृत्तिनिमित्तस्य सर्वस्य अर्थस्य सम्यगुपलब्धिः तत्र सम्पूर्णता उच्यते, पदार्थानां समाप्तिः उच्यते। स्तोकेन असंपूर्णता ईषद समाप्तिः। स्तोकेन असंपूर्णता किंचित् अवशिष्टं भवति इति कृत्वा अतः ईषद समाप्तिः इत्युच्यते। ईषद समाप्तौ इति अत्र सप्तमी विभक्तिः वर्तते। किं तात्पर्यम् एतस्य? अत्र या सप्तमी वर्तते सा अत्र सप्तम्याः वृत्तिः इत्यर्थः। कथमिति? ईषदसमाप्त्यर्थवृत्तौ या ईषदर्थ समाप्त्यर्थे वर्तमानात् प्रातिपदिकात् ईषदसमाप्त्यर्थनिष्ठ प्रातिपदिकात् इत्यपि वक्तुं शक्यते। ईषदसमाप्त्यर्थ वृत्ति प्रातिपदिकात् इत्यपि वक्तुं शक्यते। अतः अत्र वृत्तित्वं सप्तम्यर्थः। तेन ईषदसमाप्ति विशिष्टे स्वार्थे वर्तमाने इति तात्पर्यार्थम् उक्तवान् काशिकाकारः। सः कथयति ईषदसमाप्ति विशिष्टे स्वार्थे वर्तमानात् प्रातिपदिकात् एते त्रयः प्रत्ययाः भवन्ति। केचते कल्पप्रत्ययः, देश्यप्रत्ययः, देशीयर इति प्रत्ययः इति त्रयः प्रत्ययाः भवन्ति। यथा कश्चन पटुः वर्तते किंतु पूर्णता पटुत्वे पूर्णता नास्ति। ईषद
अत्र असमाप्तः असंप्राप्तः पटु कश्चन वर्तते तस्य कृते पटुकल्पः एवं उच्यते। ईषद असमाप्तः पटु इति पटुकल्पः, पटुदेश्यः पटुदेशीयः, एवं ईषद असमाप्तः मृदुः इति मृदुकल्पः, मृदुदेश्यः मृदुदेशीयः। एवं एतस्य सूत्रस्य उदाहरणानि भवन्ति। अत्र तिङस्य इति सूत्रस्यापि अनुवृत्तिर्जायते। तेन तिङन्तादपि एते प्रत्ययाः भवन्ति। तेन पचति कल्पं, जल्पति कल्पं, पचति देशं, पचति देशीयम् एवं रूपेण एतेषां प्रत्ययानामपि तत्र स्थितिर्भवति। यतो हि तिङश्च यत् सूत्रं वर्तते तत्सूत्रम् एतेषु सूत्रेषु अनुवर्तते। अतएव अत्र एते प्रयोगाः एवं भूताः एतस्यापि तिङन्तादपि भवन्ति। किं तिङश्च इत्यस्य एतस्मिन् पादे विद्यमानानि यानि सूत्राणि तेषु सर्वेषु सूत्रेषु एतस्य अनुवृत्तिर्भवति वा इति काचन जिज्ञासा भवितुमर्हति। तत्र एवं बोध्यं यत् तिङन्तेभ्यः ये प्रत्ययाः विहिताः प्रयोगे अवलोक्यन्ते त एव प्रत्ययाः तिङन्तेभ्यः भवन्ति। अतः तम प्रत्ययः, तर प्रत्ययः एते तिङन्तादपि भवन्ति। किन्तु तत्रैव ईसुन प्रत्ययः न भवति। एवमेव तत्र एवं तत्र इष्ठन् प्रत्ययः अपि न भवति, कन् प्रत्ययः अपि न भवति, रूपपिति प्रत्ययः भवति। तेन पचति रूपं, पचतो रूपम् एव रूपेण तत्र एतस्यापि प्रयोगः जायते। एवमेव कल्प प्रत्ययः, देश प्रत्ययः, देशीय प्रत्ययः एते प्रत्ययः भवन्ति। किन्तु अग्रे बहुच प्रत्ययः इति न भवति, एवं जातीय प्रत्ययोऽपि न भवति। तो इत्थम् एतेषां प्रत्ययानां तथा तथा स्थिति वर्तते विधान विषये। अत्र भाष्यकारः कथम एतत् सूत्रं व्याख्याति तावत् वयं विचारयामः। अत्र एकं वार्तिकारः वदति एकदेशीयतया तद्व्याख्यानम् इति वदन्ति व्याख्याकारः। ईषद समाप्तौ क्रियाप्रधानत्वात् लिंगवचनयोः अनुपपत्तिः पटुकल्पः पटुकल्पौ पटुकल्पाः इति। एकोऽयम् अर्थः ईषद समाप्तिर्नाम तस्य एकत्वात्
एकवचनं प्राप्नोति। अर्थात ईषद समाप्तौ इत्यत्र प्राधान्यं कस्य वर्तते? क्रियायाः प्राधान्यं वर्तते, न तु लिंगस्य वचनस्य वा। अतः लिंगवचनयोः अत्र अनुपत्ति स्यात्, न विधान प्रत्ययोः न स्यात्। अतः पटुकल्पः पटुकल्पौ पटुकल्पाः एवं प्रयोगः न भवितुमर्हति। यतो हि एकत्वस्यैव अर्थस्य प्राप्तिर्भवति। एकः अयम् अर्थः ईषद समाप्तिर्नाम तस्य एकत्वात् एकवचनं प्राप्नोति। अत्र एतद्विषये कैयटः कथं व्याख्यायति तावत् विचारणीयं वर्तते। कथम् अत्र क्रियाः प्रधानत्वात् लिंगवचनयोः अनुपत्तिः इति विषये पूर्वपक्षदृष्ट्या अत्र विचारयति कैयटः। प्रत्ययानां विधेयतया प्राधान्यात् तदर्थत्वम् ईषद असमाप्तेः इति मत्वा अत्र प्रश्नः। प्रत्ययानां विधेयतया प्राधान्यात् तदर्थत्वम् ईषद समाप्तेः इति मत्वा, अर्थात ईषद समाप्तो इति न तु प्रकृत्यर्थः अतु प्रत्ययार्थः इति मत्वा अयं प्रश्नः वर्तते। ईषद समाप्तौ यथेष्टं लिंगवचना सिद्धिः इत्यर्थः। एकत्वात् ईषद समाप्तेः अत्र एकवचनं भवति। अत्र षष्ठी प्रसंगम अत्र न कथयति। कथं गुणिगुणिनोः अत्र सर्वदा सह अयम् इति अभेद संबंधस्य अत्र विवक्षितत्वात् अत्र षष्ठी तत्रैव भवति यत्र भेदस्य कथनं भवति। यतो हि षष्ठी भेद निबन्धना जायते, अतः अत्र तस्य प्रसंगः नास्ति। यद्देवं गुणवचनानाम् आश्रयतः लिंगवचनानि, अतः लिंगवचन दोषोऽपि अत्र नास्ति इति यः कथयति तन्नैव शक्यम्। कथमिति? यथा गुडकल्पा द्राक्षाः बहुगुडा द्राक्षा, अत्र बहुगुडा द्राक्षा इति भवति। यदि ईषत् समाप्ते द्राक्षाश्रयत्वं तदा बहुगुडः इति न सिद्ध्यति। अथ गुडाश्रयं ततो गुडकल्पा इत्यपि न सिद्ध्यति। प्रश्नः भवति अत्र द्राक्षायाम् अत्र गुडस्य ईषद समाप्तिः का वर्तते चेत् कश्चन ब्रूते जिज्ञासते तर्हि किम् उत्तरं तस्य स्यात्? उच्यते येन माधुर्येण गुणेन द्राक्षायां गुड शब्दस्य प्रयोगः वर्तते तस्य ईषद असमाप्त्या गुडस्य ईषद समाप्तिः कथ्यते। अनेन आयातं यत् ईषद समाप्तित्यर्थः प्रकृत्यर्थो भवति न तु प्रत्ययार्थः। तदा प्रत्ययार्थमादाय एवं बहुतः प्रश्नः अत्र जागर्ति। अतएव अत्र भाष्यकारः एतस्य सिद्धान्तसम्मतं मतं प्रस्तौति। किंच तन्मतं प्रत्यर्थ विशेषणत्वात् सिद्धम्। एतत्सिद्धं कथमिति? न अयं प्रत्ययात् अयम् ईषद समाप्तिः अत्र प्रातिपदिकात् प्रातिपदिकात् यन्तात् आवन्तात् प्रातिपदिकाच्च ईषद समाप्त्यर्थे कल्प देश देशीयर इति प्रत्ययः भवन्ति इति अर्थः नास्ति। अपितु ईषद समाप्तौ अर्थे वर्तमानात् प्रातिपदिक यन्तात् आवन्तात् प्रातिपदिकात् कल्प देश देशीयर इत्येते प्रत्ययः भवन्ति इति सूत्रार्थः वर्तते। तदा पदार्थस्य एकत्वे एकवचनं, पदार्थस्य द्वित्वे द्विवचनं,
या एकत्वविवक्षायाम एकवचनम द्वितीयविवक्षायाम द्विवचनम बहुतविवक्षायाम बहुवचनम चेत पदार्थः पुल्लिंगः तर्हि पुल्लिंगः भवति पदार्थश्चेत् स्त्रीलिंगः स्त्रीलिंगो भवति पदार्थश्चेत् नपुंसकलिंगः तर्हि नपुंसकलिंगः भवति शब्दः तो एवं अत्र कस्य दोषः न भवति प्रगत्यर्थः स्वीकार्य लिंगम भवति वचनादिकं च भवति इति सूत्राभिप्रायः अतएव अत्र भाष्यकारः व्याख्याति प्रगत्यर्थ विशेषणत्वात् सिद्धमेतत् कथं न अयं प्रत्ययार्थः ईषद समाप्तो इति अपितु प्रकृत्यर्थः वर्तते किन्तर्हि प्रकृत्यर्थ विशेषणं युक्तम् ईषद समाप्तौ यत् प्रातिपदिकं वर्तते तस्मात् कल्पादयः भवन्ति इति सूत्रार्थः सम्पद्यते अनेन प्रश्नः भवति तर्हि एते कल्पवादयः प्रत्ययाः कस्मिन् अर्थे भवन्ति तदा उच्यते स्वार्थे भवन्ति स्वार्थे ते प्रत्ययः भवन्ति स्वार्थिकाश्च प्रकृतितः लिंगवचनानि अनुवर्तन्ते यदा स्वार्थिका भवन्ति तर्हि प्रकृत्यर्थः यः वर्तते तत्प्रकृतितः यत् लिंगवचनम् अर्थात् प्रकृतेः यल्लिंगं यच्च वचनं तत्प्रत्ययान्तस्यापि भवति स्वार्थिकाश्च प्रकृतितः लिंगवचनानि अनुवर्तन्ते अतएव अत्र एतस्य व्याख्यानं विदधाति भाष्यग्रन्थस्य कैयटः उभयानुग्रहादेव प्रकृतिरपि अनुगृहीता भवति प्रत्ययोपि द्योतकत्वात् तस्य यतो हि अत्र या प्रकृति भवति सा लिंग संख्या द्वयिनी वर्तते फलतः प्रत्ययान्तोपि प्रकृति संबद्ध लिंगवचनान्वयी भवति तो अतएव उक्तमत्र उभयानुग्रहादेव प्रकृतिरपि अनुगृहीता भवति प्रत्ययोपि द्योतकत्वात् तस्य प्रत्ययोपि द्योतकत्वात् तमेव अर्थं भक्ति अतएव स्वार्थिका एवं च स्वार्थिकत्वात् प्रकृतितः लिंगवचनानि सिद्ध्यन्ति यत्र तु नेष्यते तत्र णचः स्त्रियाम् अय इति ज्ञापकेन तदतिवृत्तिः इति वक्ष्यते तस्य अतिवृत्तिः भवति तो एवं रीत्या एतस्य समाधानम् अत्र भगवता भाष्यकारेण विहितम् अग्रे तावत् पुनः वार्तिककारः वदति प्रकृत्यर्थे चेत् लिंगवचनानुपत्तिः अर्थात् प्रकृत्यर्थः ईषदसमाधि प्रकृत्यर्थः इत्युच्यते चेत् अत्र लिंगवचनयोः अनुपपत्तिः स्यात् कथं गुडकल्पा द्राक्षा तैलकल्पा प्रसन्ना पयस्कल्पा यवागुः एते शब्दाः वर्तन्ते तो अत्र प्रकृत्यर्थम अत्र ईषद समाप्तो इति विषये अत्र प्रकृत्यर्थः अत्र ईषद समाप्तो इत्युच्यते चेत् तर्हि अत्र लिंगवचनयोः अनुपत्तिः स्यात् यथा गुडकल्पा द्राक्षा भवति तैलकल्पा प्रसन्ना भवति पयस्कल्पा अत्र यवागु भवति अत्र एतस्य तात्पर्यं किं वर्तते यत् प्रकृत्यर्थे चेत् लिंगवचनयोः अनुपत्तिः इति विषयं व्याचक्षाणः कैयटः कथयति गुडकल्पः द्राक्षा इत्यादौ गुड इयं द्राक्षा गुडः भवति अर्थात् अभेद विवक्षात्र जायते तो अभेद विवक्षायां गुडादयः द्राक्षादिषु वर्तमानाः प्रत्ययम् अनुत्पादयन्ति अत्र प्रत्ययः न भवति इत्यर्थः द्राक्षादिगत लिंगवचनोपपत्तौ नास्ति अव्याप्ति दोषः
द्राक्षादिगत लिंग वचनोपपत्तौ द्राक्षा इत्यस्य यल्लिंगम यच्च वचनम तदेव अत्र द्राक्षाकल्प इत्यत्रापि बोध्यं वर्तते। अत्र द्राक्षादिगत लिंग वचनोपपत्तौ नास्ति अव्याप्ति दोषः इति कश्चन वदति चेत् तत् उचितं नास्ति, नहि तदस्ति। गुडादयः शब्दाः इव अर्थाभ्यन्तरीकरणेन सोऽयम् इत्यभेद सम्बन्धेन द्राक्षेषु वर्तमानाः भवन्ति। अत्र गुणमया द्राक्षा इत्युक्ते अत्र किं जायते? द्राक्षादिगत अत्र गुडादयः शब्दाः इव अर्थाभ्यन्तरीकरणेन सह अयम् इत्यभेद सम्बन्धेन द्राक्षादिषु वर्तमानाः अपरित्यक्तः स्वलिंग संख्या एव अत्र अनुवर्तन्ते। तत्र बहुगुणो द्राक्षा इत्यादि सिद्ध्यति। गुणशब्देभ्यः पट्वादिभ्यः अत्र गुणशब्देभ्यः नाम गुणवाचकेभ्यः पट्वादि शब्देभ्यः एते कल्प देशी देश्य देशीयर इति प्रत्यया भवन्तेव न कश्चन दोषः। जाति शब्देभ्यस्तु कल्पादिषु भिन्न लिंग संख्या जात्यभिमाने गुणकल्पाद्रक्षा इत्यादि अत्र दोषः स्यात्। कथमिति एतद् विषये उच्यते। जाति शब्देभ्यः प्रायेण जाति शब्दाः नियतलिंगाः भवन्ति। ईशान्यूनः गुण इत्यर्थे गुणकल्पे द्राक्षे इत्येव रूपेण तत्र प्रयोगः भवति। अतः तत्र कश्चन एव भूतः दोषः नैव दृश्यते इति प्रतिपादितं भगवता भाष्यकारेण। तद्व्याख्यातृभ्यां प्रदीपोद्योत ग्रन्थाभ्यां च अग्रे तावद् विचारः प्रवर्तते। सिद्धं तु तत्संबंध उत्तर पदार्थे प्रत्ययवचनात्, अर्थात् या प्रकृत्यर्थे चेल्लिंग वचनानुपत्तिः इति या अनुपत्तिः अत्र दत्ता तस्य समाधानम् अनेन वार्तिकेन भवति। सिद्धं तु तत्संबंधे उत्तर पदार्थे प्रत्ययवचनात्। सिद्धमेतत् कथं? तत्संबंधे ईषद समाप्ति संबंधे उत्तर पदार्थे प्रत्ययो भवति इति वक्तव्यम्। अर्थात ईषद समाप्तौ इत्यर्थे अत्र उत्तर पदार्थे अत्र प्रत्ययः भवति इति वक्तव्यम्। तदा उच्यते सिद्ध्यति, किन्तु सूत्रस्य भेदः भवति। सूत्रं तर्हि भिद्यते। अतः अत्र भाष्यकारः कथयति यत् ईषद समाप्ति संबंधे उत्तर पदार्थे प्रत्ययः यः भवति इति वक्तव्यम्। यद्यपि अत्र उच्यते यद्यपि सिद्धः किन्तु सूत्रभेदः स्यात्, तदा उच्यते सूत्रभेदस्य प्रसंगे सति यथा न्यासमेव अस्तु यादृशं स्वरूपं सूत्रस्य वर्तते तथैव सूत्रं करणीयं, भिन्नता न करणीयम् इत्यर्थः। एतद् विषयेऽपि यत्र कैयटः चिन्तयति सः कथयति यत् यद्यपि उत्तरपद शब्दः समासावयवेरूढः तथापि प्रकृत्यर्थस्य पश्चात् प्रत्ययार्थस्य भावात् प्रत्ययार्थ विशेष वाचिनि द्राक्षादि पदे यौगिकः वर्तते। तेन गुणादिभ्यः उपमानवाचिभ्यः अत्र द्राक्षादि शब्दे किं भवति? यद्यपि उत्तरपद शब्दः समासादि वयवेरूढः तथापि प्रकृत्यर्थस्य पश्चात् प्रत्ययार्थस्य भावात् प्रत्यार्थ विशेष वाचिनि द्राक्षादि शब्दे अयं यौगिकः भवति। तेन गुणादिपदस्य
उपमानवाचिभ्यः उपमेय द्राक्षादौ प्रत्ययः इत्युक्तं भवति। गुड इव इयं द्राक्षा इति तत्र स्वरूपं वर्तते। अतः तत्र असमाप्तौ अत्र गुडकल्पः इत्युच्यते। इत्थम् एतस्य विषये तात्पर्यं भवति भाष्यग्रन्थस्य। अतएव अत्र उच्यते तेन यद्यपि उपमानग्रहणम् अत्र न कृतं वर्तते, तथापि सामर्थ्यात् अत्र उपमारोपमेय भावः आश्रीयते। एवं षड्वादिभ्योऽपि तत्रैव उत्पत्तिः यस्य परिपूर्णा इति विषयेऽपि ते वदन्ति। अतः अत्र किं करणीयं भवति? उच्यते तत्संबंधे ईषद समाप्ति संबंधे उत्तर पदार्थे प्रत्ययो भवति इति वक्तव्यं। कथं सिद्ध्यति? सूत्रं तर्हि विद्यते। उच्यते यथा न्यासयो यथा स्वरूपं वर्तते सूत्र तथैव करणीयं, किमपि अन्यत् न करणीयं भवति इति अत्र समाहितम्। अग्रे तावत् भाष्यग्रन्थः भवति ननु चोक्तम् ईषद समाप्तौ क्रियाप्रधानत्वात् लिङ्गवचनानुपत्तिः इति तत्परिहृतमेतत् तत्र प्रकृत्यर्थ विशेषणत्वात् सिद्धमिति। ननु चोक्तं प्रकृते चेत् लिङ्गवचनानुपत्तिः इति अग्रे तावत् कथितम् ईषद समाप्तो लिंग क्रियाप्रधानत्वात् लिङ्गवचनानुपत्तिः इति परिहृतमेतत् प्रकृत्यर्थ विशेषणत्वात् सिद्धम्। प्रकृत्यर्थ विशेषणात् सिद्धम् इत्युक्तं। ननु चोक्तम् प्रकृत्यर्थे लिङ्गवचनानुपत्तिरिति उच्यते। नैष दोषः आचार्य प्रतिज्ञापयति स्वार्थिकाः अतिवर्तन्ते तस्य कृते अत्र कथितं यत् प्रकृत्यर्थ विशेषणात् सिद्धम्। अग्रे तावत् शंका भवति ननु चोक्तं प्रकृत्यर्थे चेत् लिङ्गवचनानुपत्तिः इति अत्र आशंका कृता। तस्यापि समाधानम् अत्र कृतं वर्तते यत् नैष दोषः प्रकृत आचार प्रवृत्तिर्ज्ञापयति स्वार्थिकाः अपि वर्तन्ते। स्वार्थिकाः ये प्रत्ययः तेषामपि अनुवृत्तिर्भवति। कथमिति अत्र उक्तम् स्वार्थिकाः अतिवर्तन्ते अपि लिङ्गवचनानि यदयं न च स्त्रियामय इति सूत्रे स्त्रीग्रहणं करोति तेन एतत् सिद्धं भवति यत् स्वार्थिकाः अतिवर्तन्ते अपि लिङ्गवचनानि अपि अनुवर्तन्ते। प्रश्नः भवति यत् तेजत् ज्ञायते बहुगुणो द्राक्षा बहुतैलं प्रसन्ना बहुपयो यबागुः अत्रापि सर्वत्र प्राप्नोति। अत्र उच्यते यद्यपि एतत् ज्ञायते बहुगुणो द्राक्षा बहुतैलं प्रसन्ना बहुपया यवागुः इति अत्रापि प्राप्नोति इति तत्र शङ्कते। अत्रापि प्राप्तिः स्यात्। भाष्यकारः अत्र समादधाति नापि अतिवर्तन्ते। अत्र अतिवर्तनं न भवति। किं तात्पर्यम् एतस्य कैयटः तावत् स्पष्टं करोति। तस्य तात्पर्यम् उत्तरसूत्रे तु ग्रहणात् वक्ष्यमाण नियमार्थात् प्रकृतेर्थे लिङ्गवचने ते बहुव्युत्पन्ने भवतः अथवा स्त्रीग्रहणेन अनुवृत्ति नियमाभावः ज्ञाप्यते इत्यनुवृत्त्यतिवृत्ति यथा प्रयोगं भवतः अथवा काशुगोणिभ्यां ष्टरच् इति षित्कर्णेन स्त्रियां गीषेण गीषर्थेन अनुवृत्तिरपि ज्ञाप्यते इत्युभय सिद्धि इत्यवरूपेण कैयटः तस्य व्याख्यानं करोति। भाष्यकारः पुनः कथयति किं पुनः इह उदाहरणम् अर्थात् एतस्य सूत्रस्य
किम् उदाहरणं भवति एतत् प्रत्ययत्रयविधानेन उच्यते पटुकल्पः मृदुकल्पः इति। भाष्यकारः कथयति नैतदस्ति, एते द्वे उदाहरणेन भवतः। कथमिति? निर्ज्ञातस्य अर्थस्य समाप्तिर्वा भवति, विसमाप्तिर्वा। निर्ज्ञातस्य यः अर्थः पूर्वं नैव ज्ञातः, तस्य अर्थस्य समाप्ति अर्थात पूर्णोपलब्धिर्भवति, अथवा विसमाप्ति, विसमाप्तिर्वा भवति। एवं अत्र निर्ज्ञातस्य अर्थस्य समाप्तिर्वा भवति, विसमाप्तिर्वा भवति। गुणश्च अत्र अनिर्ज्ञातः, अतः अत्र इत्थं भवितुमर्हति। इदं तर्हि गुडकल्पा द्राक्षा, तैलकल्पा प्रसन्ना, पयस्कन्धः यवागुः इति प्रयोगः स्यात्। भाष्यकारः कथयति यथा गुण अनिर्ज्ञातः वर्तते तथैव द्रव्यमपि अनिर्ज्ञातं वर्तते। तेन एतदपि अयमपि प्रयोगः स्यात्। कृतकल्पं, मुक्तकल्पं, पीतकल्पम् इति। यदेव पाटवम् इतीन्द्रया अत्र उच्यते यत् द्रव्यमपि अनिर्ज्ञातं वर्तते। इदं तर्हि कृतकल्पं, भुक्तकल्पं, पीतकल्पम् इति एवम् अत्र विचारितं वर्तते। अतः यथा गुणः अत्र अनिर्ज्ञातः भवति, एवं द्रव्यमपि अनिर्ज्ञातं भवति। तत्रापि एवं भूतः प्रश्नः भवितुमर्हन्ति। अग्रे तावत् उच्यते यत् तान्तात् प्रत्यय विधानानुपपत्तिः तस्य भूतकाल लक्षणत्वात् कल्पादीनां च असमाप्ति वचनात् इति वार्तिकं वार्तिककारः प्रस्तुतवान्। किं तात्पर्यम् एतस्य वार्तिकग्रन्थस्य? विचारयामस्तावत्। अत्र उच्यते तान्त प्रत्यय विधेः अनुपपत्ति। तान्त प्रत्यय विधानस्य अत्र अनुपत्तिः प्राप्नोति। कथं प्राप्नोति आपत्तिः? उच्यते तस्य भूतकाल लवणत्वादीनां कल्पनात्। एतद् विषये उच्यते यत् तान्त प्रत्यय विधेः अनुपत्तिः कथं भवति, किं कारणं तस्य अनुपत्तेः? उच्यते तस्य भूतकाल लक्षणत्वात्। ता प्रत्ययस्य यद् विधानं भवति तत्र भूतकाले भवति। भूतकाले एव तः प्रत्ययस्य प्रयोगः जायते। तः प्रत्ययस्य तवत् प्रत्ययस्य भूतकाले अनुपत्तिः। तान्त प्रत्यय विधेः अनुपत्तिः। किं कारणं? तस्य भूतकाल लक्षणत्वात्। भूतकाले एव तस्य प्रयोगः भवति। भूतकाल लक्षणः क्तः प्रत्ययः वर्तते, भूतकाले अर्थे वर्तते। कल्पादीनां च असमाप्ति वचनात् विसमाप्ति वचनाश्च कल्पादयः वर्तन्ते। न च अस्ति संभवः यद् भूतकालश्च स्यात् असमाप्तिश्च। एवं अनुभवति भूतकालोऽपि स्यात् असमाप्तिश्चापि स्यात्। अत्र अस्ति इति प्रयोगः न स्यात्। तो एवं अत्र तस्य भूतकाल लक्षणत्वात् भूतकाल लक्षणः तः अर्थात भूतकाल विषये अत्र प्रत्ययस्य विधानं भवति। कल्पादीनां च असमाप्ति वचनात्। कल्पादयः ये प्रत्ययः वर्तन्ते, यदा प्रकृतिः
असमाप्त्यर्थं वदति। असमाप्त्यर्थे ईषद समाप्त्यर्थे वर्तमानः भवति, तदा विसमाप्ति वचनस्य कर्पादः इत्यच भवति। तर्हि अत्र एते प्रत्ययाः तथा अपि कल्पयितुं शक्यन्ते। न चास्ति संभवः यद उद्भूत कालाश्च स्यात् असमाप्तिश्च। एवं अत्र विचारः आयाति किं करणीयमत्र। एतत् समाधानमत्र वदति भाष्यकारः। यतक्तस्य भूतकाललक्षणत्वात् भूतकाललक्षणः क्तः कल्पादीनां च असमाप्तिवचनात् असमाप्तिवचनास्य कल्पादयः। अतः एतद्विषये उच्यते सिद्धं तु आशंसायां भूतवचनात्। एतत् सिद्धं कथं सिद्धम्? आशंसायां भूतवच्च इत्येवम् अत्र भविष्यति। आशंसायां भूतवच्च इत्येवम् इत्येषमत्र अत्र सिद्धं तु आवचनात्, तो अत्र आशंसायां भूतवच्च इत्येवम् अत्र भविष्यति, अन्यत् किमपि न भविष्यति। अतः तो अत्र एवं कल्पितं कोता भाष्यकारेण आशंसायां भूतवच्च इत्येवम् अत्र भविष्यति इत्थम् अत्र कथितवान्। अत्र न कैयटोऽपि तथैव व्याख्याति। सः कथयति भविष्यत्कालायाः ईषदसमाप्तायाः क्रियायाः आशंस्य अत्र मानत्वात् इत्यर्थः। इतः तः मतिविधिपूजार्थेभ्यश्च इति वर्तमानात् कालविषयात् क्तान्तादपि प्रत्ययः अत्र प्राप्नोति। इत्थम् अत्र एतस्य सूत्रस्य विषये अत्र कैयटः कथयति ईतः क्तः मतिबुद्धिपूजार्थेभ्यश्च इति वर्तमानात् काल विषयतान्तादपि प्रकृत्यर्थः क्तान्तादि प्रत्ययैः भाव्यं ज्ञातकल्पं पूजितकल्पम् इत्यपि प्रयोगः भवति। यथा तिङन्तादपि पचति कल्पम् इत्यादि भवति। यदापि क्रिया एकदेशापवर्गाश्रयेण भूते केवलं विधीयते तत्र केवलम् अक्तः विधीयते तदापि कल्पादयः भवन्ति, तेन कृतकल्पम् अति भवति। एवं तत्र अग्रे तत्र विचारः प्रवर्तते यत् यथा तिङन्तादपि पचति कल्पं यदापि क्रियैकदेशापवर्गश्रयेण तत्र एवं रीत्या अत्र एते प्रत्ययाः भवन्ति कृतकल्पं वस्तुम्। एवञ्च कृताकृतादयः एकदेशकरणाश्रयः प्रयोगः अत्र सिद्धाः भवन्ति। सफलक्रियापवर्गाश्रय भूत यः अत्र भूतकाल विषयः अत्र किं भवति? कृताकृतादयः एकदेशकरणाश्रयाः प्रयोगाः यथा अत्र भवन्ति तेषां तथैव तेषाम् अत्र सत्तापि जायते। सकल क्रियापवर्गाश्रय भूतकाल विषयता प्रत्ययस्य आक्षेपे तु अत्र चोद्यप्रति समाधाने एवं च कालत्रय विषयेभ्यः तिङन्तेभ्यः कल्पादयः भवन्ति। पचति कल्पं पक्षति कल्पम् अपाक्षित कल्पम् इति। अर्थात भूतकाले भवति, भविष्यत्काले भवति, वर्तमानकाले प्रत्ययः भवति। इदं चापि उदाहरणं
पटुकल्पः मृदुकल्पः अत्रापि अयं प्रयोगः सञ्जातः। एवमेव अग्रे तावत् उच्यते ननु चाप्युदाहरणं पटुकल्पः मृदुकल्पः ननु चोक्तं निर्गातस्य अर्थः समाप्तिर्वा भवति विसमाप्तिर्वा भवति गुणश्च अनिर्देशः तर्हि एते प्रयोग कथं भवन्ति बहुपटका बहुकल्प इति। अतः अत्र एवम् उच्यते। भाष्यकारः कथयति अत्र यद् भवतः कथनं वर्तते निर्गातस्य अर्थस्य किं तात्पर्यम् यत्र नागेशभट्ट तत्र अत्र विचारितवान् नागेशभट्टः तद्विषये किं कथनीयं वर्तते इत्यपि अत्र अवलोकनीयमस्ति। अत्र भाष्यकारः कथयति पूर्वं तत्र स्मारितवान् यत् निर्गातस्य अर्थसमाप्तिर्वा भवति विस्माप्तिर्भवति गुणस्य तत्र अनिर्ज्ञातः भवति निर्ज्ञातः न भवति। तत्र गुणस्य निर्ज्ञानं कथं जायते इति विषये वदति भाष्यकारः। लोकतः व्यवहारं दृष्ट्वा गुणस्य निर्ज्ञानं निशेषेण ज्ञानं। यथा पटुरयं ब्राह्मणः इत्युच्यते यः लघुना उपायेन अर्थान् साधयति सः पटुः। पटुकल्पः अयम् इत्युच्यते यो न तथा साधयति सः पटुकल्पः। एवं चापि उदाहरणं वर्तते गुडकल्पः द्राक्षाः तैलकल्पः प्रसन्नाः पयस्कल्पाः यवागुः। एवमपि अत्र प्रयोगः भवति। अग्रे तावत् भाष्यकारः कथयति इदं चापि उदाहरणं गुडकल्पः द्राक्षा तैलकल्पः प्रसव पयस्कल्पः यवागुः ननु चोक्तं द्रव्यमपि अनिर्ज्ञातं भवति लोकतः द्रव्यमपि निर्ज्ञातं। तात्पर्यं किं वर्तते लोकतः एव द्रव्यस्यापि ज्ञानं भवति गुणस्यापि ज्ञानं भवति तेनैव ज्ञानेन ईषदसमाप्तौ इत्यर्थे वर्तमानात् प्रातिपदिकात् अत्र एते प्रत्ययाः कल्पप्रत्ययः देशप्रत्ययः देशीयप्रत्ययः इति सर्वे प्रत्ययाः भवन्ति। तीर्थम् एतस्य सूत्रस्य व्याख्यानं सम्पद्यते अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।